ॐ श्रीपरमात्मने नमः अथ दशमोऽध्यायः विभूतियोगः श्रीभगवानुवाच भूय एव महाभाहो शृणु मे परमौ वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुःसुरगणाः प्रभवन्न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्तिलोकमहेश्वरम् असम्मूढः समर्थेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यन्दमः शमः सुखं दुःखम् भवो भावः भयञ्चाभयमेव च अहिंसा समता तुष्टिः तपोदानयशो यशः भवन्ति भावा भूतानां मत्तयेव पृथक्विदाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः एषा लोकैमाः प्रजाः एता एताविभूतियोगञ्च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते माम् बुधा भावसमन्विताः मच्चित्तामद्गतप्राणाः बोधयन्तः परस्परम् कथयन्तश्च मा नित्यम् तुष्यन्ति च रमन्ति च तेषाम् सततयुक्तानाम् भजताम् प्रीतिपूर्वकम् तदा मिबुद्धियोगन्तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजन्तमः नाशयाम्यत्मभावस्थः ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म धाम पर पवित्रं परमं भवान् पुरुषं शाश्वतम् दिव्यम् आदिदेवमजौ विभुम् आहुस्त्वा ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयञ्चैव प्रवीशि मे सर्वमेतदृतं मन्ये यन्मा वदसि केशव न हि ते भगवन्व्यक्तिम् स्वयमेवात्मनात्मानं वेत्थत्वम् पुरुषोत्तम भूतभावनभूतेश देवदेव वक्तुमर्हस्य शेषेण दिव्याह्यात्मविपूतयः याभिर्विभूतिभिर्लोकान् इमां स्वप्यतिष्ठसि कथो विद्यामहै योगिन् त्वाम् सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगम् विभूतिञ्च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्यात्म विभूत प्राधान्यत कुश्रेष्ठ नास्तो विस्तरस्य मे अहमात्मा गुड़ाकेश सर्वूताशय स्थित अहमातिश्य मध्य भूता आदि यानामाह विष्णुहो ज्योतिषाम रविरम शुमान मरीचर्मर्तामस्नी नक्षत्रणामहं शशि वेदानाम सामवेदोस्मी देवानाम निवासवः इन्द्रियाणाम मनस्स्यास्मी भूतानामस्मि चेतना

तरसामस्नि सागरः महर्षीणां भृगुरहं गिरिमस्य एकमक्षरं यज्ञानां एक जपयज्ञोस्मि एक स्थावराणां हिमालयः अश्वत्थसर्वरुक्षाणां देवर्षीणां च गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां वित्थि माममृतोद्भवम् ऐरावतङ्गजेन्द्राणाम् नराणाञ्च नराधिपम् धेनो नामस्मि कामथुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमाचास्मि यमः संयमतामहम् प्रह्लादास्मी दैत्या काल कलयता मृगेन्द्रोहम वैनते य पक्षिण पवन पवता शस्त्रम झषाण मकरस्ोतमस्मे सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्याविद्यानां वादः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालः खाता हौ विश्व मुख मृत्यु सर्वराश्चा उद्भवश्च भविष्यता कीर्तिश्रीर्वाच नारीण स्मृति दृति क्षमा बृहस्सा गायत्री गायी छंदम मासानां मार्गशीर्षोऽहम् ऋतूनांकुसुमाकरः जूतञ्चलयतामस्मि तेजस तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं कृष्णीनावासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहौ व्यासः कवीनामुषणा कविः दण्डोदमयतामस्मि नीतिरस्मि मौनं मौनञ्चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजन्तदहमर्जुन न तदस्ति विनायत्यात् मया भूतञ्चराचरम् नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तपेष तुदेशतः प्रोक्तः विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वम् श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वम् मम तेजोंशसम्भवम् अथवा बहुनैतेन कितेन तवार्जुन विष्टभ्याहमिदं कृत्नम् एकांशेन स्थितो जगत् ओम तत्सदिति श्रीमद् भगवत् गीतासु उपनिषत्सु ब्रह्म विज्ञाया योग शास्त्रे श्री कृष्णार्जुन संवादे विभूति योगो नाम दशमो ओम श्री परमात्मने नमः अथ एकादशोऽध्याय विश्वरूपदर्शनयोगः अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तौ वचस्तेन मोहो यौ विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशोमया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यम् मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वम् दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान्वसून् रुद्रान् अश्विनो मरुतस्तथा बहून्यद्रष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थं जगत्कृत्नं पश्याद्य सचराचरम् मम देहे गुडाकेश यच्छान्यद्रष्टुमिच्छसी न तु मां शक्यसे द्रष्टुमने स्वचक्षुषा दिव्यं ददामि चक्षुः पश्य मे संजय उवाच एव ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरथरम् दिव्यगन्धानुलेपनं सर्वाश्चर्यमयन्देवम् अनन्तौ विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः

अर्जुन उवाच पश्यामि देवां तव सर्वां तथा सर्वां ब्रह्माणमीशं ब्रह्माणमीशङ्कमलासनस्थम् ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रम् पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तन्नमध्यन्न पुनस्तवादिम् पश्यामि विश्वेश्वर विश्वरूप किरीटिनम् गदिनञ्चक्रिणञ्च तेजोराशिं सर्वतो दीप्तिमन्तम् पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्ता नलार्कद्युतिमप्रमेयम् त्वमक्षरम् परमौ वेदितव्यम् त्वमस्य विश्वस्य परन्निधानम् त्वमव्ययशाश्वतधर्म गोप्ता सनातनस्त्वम् पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वान्तीप्तहुताशवक्त्रम् स्वतेजसा विश्वमिदन्तपन्तम् द्यावापृथिव्योरिदमन्तरम् हि व्याप्तम् त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रन्तवेदम् लोकत्रयं प्रव्यथितं महात्मन् आमिहित्वाम् त्वां सुरसङ्खा विशन्ति केचिद् भीताः प्राञ्जलर् कृणन्ति महर्षिसिद्धसङ्खाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्यावसहो एच साध्या विश्वेशविनौ मर्तशोष्म पाश्च कंथर्वयक्ष असुर सिध्वा संघाः वीक्षन्तेत्वां विस्मिताश्चैव सर्वे रूपं महते बहुवक्त्र महाबाहो बहुबाहूरपादं बहुतरं बहुदं श्राकरालम् दृष्ट्वा लोकाः प्रव्यथितास्तथाहम् नभस्पृशन्ति दीप्तमनेकवर्णम् व्याताननन्दीप्तविशालनेत्रम् दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं विन्दामि शमं विष्णो दंशाकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निफानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी चत्वान् धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्खैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणाविशन्ति तं शाकरालानि भयानकानि सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदी नाम बहवों बुवेगा समुद्र में वापी मुखात्रवंती तथा तवामी नरलोक वीरा विशंति वक्त्रान्य भी यथा प्रदीप संज्वलनं पतंगा विशंति नाशाय समृत्थवेगा

आख्याहि मे को भवानुक्र रूपः नमोस्तुते देव वरप्रसीद विज्ञातुमिच्छामि भवन् समाद्यं नहि प्रजानामि तव प्रवृत्तिं श्री भगवानुवाच कालोस्मि लोकक्षयकृत का समाहर्तुमिह प्रवृत्तः ऋते पित्वान्न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथा योथ वीरान् मया हतां स्वञ्जहिमाव्यथिष्ठाः युध्य सपत्नान् सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदम् भीतभीतः प्रणम्य अर्जुन उवाच स्थाने हृषिकेश तव प्रकीर्त्य जगत प्रहृष्यत्यनुरज्यते च रक्षां सिपीतानि दिशोत्रवन्ते सर्वे नमस्यन्ति च सिद्ध संखाः कस्मात् च तेन नमेरेन महात्मन गरीयसे ब्राह्मणो व्यादिकर्त्रे अनंत जगन्निवास त्वमक्षरं सदसत् तत्परञ यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानम् वेत्तासि वेत्यञ्च परञ्च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते स्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादखकृष्टतस्ते नमोऽस्तु ते सर्वत एव सर्वे अनन्तवीर्यामितविक्रमस्त्वम् सर्वं समाप्नोषि ततोऽस्ति सर्वः सखेति मत्वा प्रसभं यदुक्तम् हे कृष्ण हे यादव हे सखेति अजानता महिमानन्तवेदम् मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमसत्कृतोऽसि विहार शय्यासन भोजनेषु एकोथवाप्यच्युत तत्समक्षम् तत्क्षामयेत्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्यभ्यधिकः लोकत्रयेप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिताय कायम् प्रसादये त्वामहमीषमीढ्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् अदृष्ट्वा पूर्वम् दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तं इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयौ विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् नवेदायेक्या न चक्रिया फिर न तपो फिर उक्राई है एवं रूपशक्य अहंरुलोके दृष्टुन्त अदन्येना कुरु प्रवीरा मातेव्या था माजविमुट्ठा पावहा त्रुष्ट्वारुपंकोरमेद्रममेदम व्यपेतभिः प्रीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनो वासुदेवस्तथोक्त्वा स्वकंरूपं दर्शयामास भूयः आश्वासयामास च भीतमेनम् भूत्वा पुनः सौम्यवपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपम् तव सौम्यं जनार्दन इदानीमस्ति संवृत्तः सचेताः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मसु यन्म देवा अप्यस्य रूपस्य नित्यन्दर्शनकाङ्क्षिणः नाहौ वेदैर्नतपसा न दानेन न चेजया शक्य एवं द्रष्टुं दृष्टवानसि मा यथा भक्त्या त्वनन्यया शक्यः अहमेव विथोऽर्जुन ज्ञातुं द्रष्टुञ्च तत्त्वेन प्रवेष्टुञ्च परन्तप मत्कर्मकृन् मत्परमः मद्भक्तः मत सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः समामीति पाण्डव ओम तत्सदिति श्रीमद् भगवत् गीतासु उपनिषत्सु ब्रह्म विज्ञायाय योग शास्त्रे श्री कृष्ण अर्जुन संवादे विश्व दर्शन योगो नाम एकादशोध्यायः ओम श्री परमात्मने नमः अथ अथ्वादशोध्या भक्ति अर्जुन उवाच एवं सततयुक्ताये पर्युपासते ये चाप्यक्षरम्यक्त तेषांके योगवित्तमाः श्री भगवानुवाच मय्या वेश्य मनो ये मां नित्ययुक्तावुपासते श्रद्धया परयोपेताः ते, परयो ते युक्ततमा मताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यञ्च कूटस्थमचलन्ध्रुवम् सन्नियम्येन्द्रियग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्यस्य मत्पराः अनन्येनैव योगेन मान्ध्यायन्तमुपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशित चेतसां मय्येव मन आथत्वा मयि बुद्धिन्निवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वन्न संशयः अथ चित्तं समाधातुं नशग्नोषि मयि स्थिरं अभ्यास योगेन ततः मामिच्छाप्तं धनंजय अभ्यास्ये समर्थोसि मत्कर्म परमो भव मदर्थमपिर्माणि कुर्वन्तिद्धिमा वास्यसि अथैतदप्य शक्तोसि कर्तुम् मद्योगमाश्रितः सर्वकर्मफलत्यागम् ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानौ विशिष्यते ध्यानात् कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहंकारः समदुःखसुखः क्षमी संतुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पित यो मद्भक्तः स प्रियः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यस्सचमे प्रियः अनपेक्षशुचिर्दक्षः उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मत समे प्रिय यो न हृष्यति न द्वेष्टि न शोचति न कांक्षति शुभा शुभ परित्यागे भक्ति मान्य समे प्रिय सम शत्रो च मित्रे च तथा मानापमानयोः शीतोष्ण सुख समःसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी तिर्मौनि सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तम् पर्युपासते श्रद्धथाना मत्परमाः भक्ता मे प्रिया ओं तत्सदी श्रीमद्भगवीतासु उपनिषत्सु ब्रह्म विद्यास्त्रे श्रीकृष्णर्जुन संवाद भक्ति नाम